प्रभुं प्राणनादं विभुं विश्वनादं जगन्नादनादं सदानन्दभाजं भवद्भव्यभूतेश्वरं भूदनादं शिवं शङ्करं शम्भुमेशानमीढे गलेरुण्डमालं तनौ सर्पजालम् महाकालकालं गणेशादिपालं जडाजूडगङ्गोत्तरङ्गैर्विशालं शिवं शङ्करं शम्भुमीशानमीढे मुदामागरं मागरं मण्डनं मण्डयन्तं महामण्डलं ते अनादिं ह्यपारं महामोहमारं शिवं शङ्करं शम्भुमेशानमीढे तडोधोनिवासं महाटाट्टहासं महापापनाशं सदा सुप्रकाशम् गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमिधे गिरीन्द्रात्मजासङ्गृहीतार्ददेहं गिरौ संस्थितं सर्वदा सन्निगेहं परब्रह्मब्रह्मादिभिर्वन्द्यमानम् शिवं शङ्करं शम्भुमिशानमीढे कपालं त्रिशूलं कराभ्यां ददानं पदाम्बोजनं रायकामं ददानं बलिवर्धयानं सुराणां प्रधानं शिवं शङ्करं शम्भुमिशानमिढे शरच्चन्द्रगात्रं गुणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपर्णाकळत्रं चरित्रं विचित्रं शिवं शङ्करं शम्भुमीशानमीढे हरं चिदा भूविहारं भवं वेदसारं सदा निर्विकारम् श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीढे स्तवं यप्रभाते नरशूलपाणे डेल्सर्वदा भर्गभावानुरक् सपुत्रं धनं दान्यमित्रं कलत्रं विचित्रै समाराध्य मोक्षं प्रयाति इति श्रीशिवाष्टकं सम्पूर्णम्